सद्गुरुनाथ महाराज की जय। पार्वती पतये हर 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 महादेव। अथ श्री गुरुगीता प्रारम्भः। ॐ अस्य श्री गुरुगीता स्तोत्रमन्त्रस्य भगवान् सदाशिव ऋषिः नानाविधानि छन्दांसि श्री गुरु परमात्मा देवता। हम बीजं सह शक्तिः क्रोम कीलकं श्री गुरु प्रसाद सिद्ध्यर्थे झपे विनियोगः। अथ ध्यानम्। हंसाभ्यां परिवृत्तपत्रकमलै दिव्यै जगत्कारणै विश्वोत्कीर्णमनेकदेहनिलयै स्वच्छन्दमात्मेच्छया। तद्योतं पदसंभवं तु चरणं दीपाङ्कुरग्राहिणं प्रत्यक्षाक्षरविग्रहं गुरुपदं ध्यायेत् विभुं शाश्वतम्। मम चतुर्विधपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। ऋषयः ऊचुः गुह्यात् गुह्यतरा विद्या गुरुगीता विशेषतः। ब्रूहीणः सूत कृपया शृणुमः त्वत्प्रसादतः। सूत उवाच कैलासशिखरे रम्ये भक्तिसन्धाननायकं प्रणम्य पार्वती भक्त्या शङ्करं पर्यपृच्छत। श्रीदेव्युवाच ॐ नमो देवदेवेश परात्पर जगद्गुरो सदाशिव महादेव गुरुदीक्षां प्रदेहि मे। केन मार्गेण भो स्वामिन् देहि ब्रह्ममयो भवेत्। त्वं कृपां कुरु मे स्वामिन् नमामि चरणौ तव। ईश्वर उवाच मम रूपासि देवी त्वं त्वत्प्रीत्यर्थं वदाम्यहं। लोकोपकारकः प्रश्नो न केनापि कृतः पुरा। दुर्लभं त्रिषु लोकेषु तत्शृणुष्व वदाम्यहं। गुरुं विना ब्रह्म नान्यत् सत्यं सत्यं वरानने। वेदशास्त्रपुराणानि इतिहासादिकानि च मन्त्रयन्त्रादिविद्याश्च स्मृतिरुच्चाटनादिकम्। शैवशाक्तागमादीनि अन्यानि विविधानि च अपभ्रंशकराणिह जीवानां भ्रान्तचेतसाम्। यज्ञो व्रतं तपोदानं जपस्तीर्थं तथैव च गुरुतत्त्वम् अविज्ञाय मूढास्ते चरते जनाः। गुरुर्बुद्ध्यात्मनो नान्यत् सत्यं सत्यं न संशयः। तद्लाभार्थं प्रयत्नस्तु कर्तव्यो हि मनीषिभिः। गूढविद्या जगन्माया देहे चाज्ञानसम्भवा। उदय यत्प्रकाशेन गुरुशब्देन कथ्यते। सर्वपापविशुद्धात्मा श्रीगुरोः पादसेवनात्
देहि ब्रह्म भवेत् यस्मात् त्वत्कृपार्थं वदामि ते। गुरुपादाम्बुजं स्मृत्वा जलं शिरसि धारयेत् सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः। शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसां गुरुपादोदकं सम्यक् संसारहरणवतारकम्। अज्ञानमूलहरणं जन्मकर्मनिवारणं ज्ञानवैराग्यसिद्ध्यर्थं गुरुपादोदकं पिबेत्। गुरोः पादोदकं पीत्वा गुरोरुच्छिष्टभोजनं गुरुमूर्ते सदा ध्यानं गुरुमन्त्रं सदा जपेत्। काशीक्षेत्रं तन्निवासो जाह्नवीचरणोदकं गुरुः विश्वेश्वरः साक्षात् तारकं ब्रह्म निश्चितम्। गुरोः पादोदकं यत्तु गयासौ सक्षयो वटः तीर्थराजप्रयागश्च गुरुमूर्त्यै नमो नमः। गुरुमूर्तिं स्मरेत् नित्यं गुरुः नाम सदा जपेत्। गुरोः आज्ञां प्रकुर्वीत गुरोः अनन्य भावयेत्। गुरुवक्त्रस्थितं ब्रह्म प्राप्यते तत्प्रसादतः। गुरोः ध्यानं सदा कुर्यात् कुलस्त्री स्वपते यथा। स्वाश्रमं च स्वजातिं च स्वकीर्तिपुष्टिवर्धनम् एतत् सर्वं परित्यज्य गुरोः अनन्य भावयेत्। अनन्यः चिन्तयन्तो मां सुलभं परमं पदं तस्मात् सर्वप्रयत्नेन गुरुराराधनं कुरु। त्रैलोके स्फुटवक्तारो देवाद्यः शूरपन्नगाः गुरुवक्त्रस्थिता विद्या गुरुभक्त्या तु लभ्यते। गुकारस्तन्धकारश्च ऋकारस्तेज उच्यते। अज्ञानग्रासकं ब्रह्म गुरुः एव न संशयः। गुकारः प्रथमो वर्णो मायादिगुणः भासकः। ऋकारो द्वितीयो ब्रह्म मायाभ्रान्तिविनाशनम्। एवं गुरुपदं श्रेष्ठं देवानामपि दुर्लभं। हा हा हो हो गणैश्चैव गन्धर्वैश्च प्रपूज्यते। ध्रुवं तेषां च सर्वेषां नास्ति तत्त्वं गुरोः परम्। आसनं शयनं वस्त्रं भूषणं वाहनादिकम् साधकेन प्रदातव्यं गुरुसन्तोषकारकम्। गुरोः आराधनं कार्यं सजीवित्वं निवेदयेत्। कर्मणः मनसा वाचा नित्यम् आराधयेत् गुरुं। दीर्घदण्डं नमस्कृत्य निर्लज्जौ गुरुसन्निधौ। शरीरम् इन्द्रियं प्राणान् सद्गुरुभ्यो निवेदयेत्। आत्मदारादिकं सर्वं सद्गुरुभ्यो निवेदयेत्। कृमिकीटभस्मविष्टा दुर्गन्धिमलमूत्रकं श्लेष्मरक्तं त्वचामासं वञ्चयेत् नवरानने। संसारवृक्षमारूढः पतन्तो नरकार्णवे। येन चैवोद्धृताः सर्वे तस्मै श्रीगुरुवे नमः।
गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुरेव परब्रह्म तस्मै श्रीगुरुवे नमः। हेतवे जगतामेव संसारावसेतवे प्रभवे सर्वविद्यानां शम्भवे गुरुवे नमः। अज्ञानं तिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। त्वं पिता त्वं च मे माता त्वं बन्धुः त्वं च देवता संसारप्रतिबोधार्थं तस्मै श्रीगुरुवे नमः। यत्सत्येन जगत्सत्यं यत्प्रकाशेन भाति तत् यदानन्देन नन्दन्ति तस्मै श्रीगुरुवे नमः। यस्य स्थित्या सत्यमिदं यद्भाति भानुरूपतः प्रियं पुत्रादि यत्प्रीत्या तस्मै श्रीगुरुवे नमः। येन चेतयते ह्येदं चित्तं चेतयते नयं जाग्रत्स्वप्नसुषुप्त्यादि तस्मै श्रीगुरुवे नमः। यस्य ज्ञानातीतं विश्वं न दृश्यं भिन्नभेदतः सदेकरूपरूपाय तस्मै श्रीगुरुवे नमः। यस्य मतं तस्य मतं मतं यस्य न वेदस अनन्यभावभावाय तस्मै श्रीगुरवे नमः। यस्य कारणरूपस्य कार्यरूपेण भाति यत् कार्यकारणरूपाय तस्मै श्रीगुरवे नमः। नानारूपम् इदं सर्वं न केनाप्यस्ति भिन्नता कार्यकारणता चैव तस्मै श्रीगुरवे नमः। यदङ्घ्रिकमलद्वन्द्वं द्वन्द्वतापनिवारकं तारकं सर्वदापद्य श्रीगुरुं प्रणमाम्यहम्। शिवे क्रुद्धे गुरुस्त्राता गुरौ क्रुद्धे शिवो नहि तस्मात् सर्वप्रयत्नेन श्रीगुरुं शरणं व्रजे। वन्दे गुरुपदद्वन्द्वं वाङ्मनश्चित्तगोचरं श्वेतरक्तप्रभाभिन्नं शिवशक्त्यात्मकं परम्। गुकारं च गुणातीतं ऋकारं रूपवर्जितं गुणातीतस्वरूपं च यो दध्यात् स गुरुस्मृतः। अत्रिनेत्रः सर्वसाक्षी अचतुर्बाहुरच्युतः अचतुर्वदनो ब्रह्मा श्रीगुरुः कथितप्रिये। अयं मयाञ्जलिरबद्धो दयासागरवृद्धये यदनुग्रहतो जन्तु क्षेत्रसंसारमुक्तिभाक्। श्रीगुरोः परमं रूपं विवेकचक्षुषोऽमृतं मन्दभाग्या न पश्यन्ति अन्धः सूर्योदयं यथा। श्रीनाथचरणाद्वन्द्वं यस्यां दिशि विराजते तस्यै दिशि नमस्कुर्यात् भक्त्या प्रतिदिनं प्रिये। तस्यै दिशै सतत अञ्जलिरेष आर्यै प्रक्षिप्यते मुखरितो मधुपैर्बुधैश्च। जागर्ति यत्र भगवान् गुरुचक्रवर्ती विश्वोदय प्रलय नाटक नित्य साक्षी।
श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धोगं बटुकत्रयं पदयुगं दूतीक्रमं मण्डलम् वीरानजष्टचतुष्कषष्टिनवकं वीरावली पञ्चकं श्रीमन्मालिनीमन्त्रराजसहितं वन्दे गुरोर्मण्डलम् अव्यस्तैः सकलैः सुदीर्घमनिलैर्व्याधिप्रदैः दुष्करैः प्राणायामशतैरनेककरणैः दुःखात्मकैः दुर्जयैः यस्मिन् अभ्युदिते विनश्यति बली वायुः स्वयं तत्क्षणात् प्राप्तुं तत्सहजं स्वभावमनिशं सेवध्वमेकं गुरुम् स्वदेशिकस्यैव च शरीरचिन्तनं भवेदनन्तस्य शिवस्य चिन्तनं स्वदेशिकस्यैव च नामकीर्तनं भवेदनन्तस्य शिवस्य कीर्तनम् यत्पादरेणुकणिका कापि संसारवारिधेः सेतुबन्धायते नाथं देशिकं तमुपास्महे यस्मादनुग्रहं लब्ध्वा महदज्ञानमुत्सृजेत् तस्मै श्रीदेशिकेन्द्राय नमश्चाभीष्टसिद्धये पादाब्जं सर्वसंसार दावानलविनाशकं ब्रह्मरन्ध्रे स्थितं भोज मध्यस्थं चन्द्रमण्डले अकथाद्रित्रिरेखाब्जे सहस्रदलमण्डले हंसपार्श्वत्रिकोणे च स्मरेत् तन्मध्यगं गुरुम् सकलभुवनसृष्टिः कल्पिताशेषपुष्टिः निखिलनिगमदृष्टिः सम्पदं व्यर्थदृष्टिः अवगुणपरिमाष्टिः तत्पदार्थैकदृष्टिः भवगुणपरमेष्टिः मोक्षमार्गैकदृष्टिः सकलभुवनरङ्ग स्थापनास्तम्भयष्टिः सकरुणारसवृष्टिः तत्त्वमाला समष्टिः सकलसमयसृष्टिः सच्चिदानन्ददृष्टिः निवसतु मयि नित्यं श्रीगुरोः दिव्यदृष्टिः अग्निशुद्धसमं तात ज्वलापरिचकाधिया मन्त्रराजम् इमं मन्ये अहर्निशं पातु मृत्युतः तदेजति तन्नैजति तद्दूरे तत्समीपके तदन्तरस्य सर्वस्य तदु सर्वस्य बाह्यतः अजहमजरहं च अनादिनिधनस्वयम् अविकारश्चिदानन्द अणीयान्महतो महान् अपूर्वाणां परं नित्यं स्वयं ज्योतिर्निरामयं विरजं परमाकाशं ध्रुवमानन्दमव्ययम् श्रुतिः प्रत्यक्षमितिहासम् अनुमानश्चतुष्टयं यस्य चात्मतपोवेद देशिकं च सदा स्मरेत् मननं यद्भवं कार्यं तद्वदामि महामते साधु त्वं च मया दृष्ट्वा त्वयि तिष्ठति साम्प्रतम् अखण्डमण्डलाकारं
व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। यस्य स्मरणमात्रेण ज्ञानम् उत्पद्यते स्वयं य एव सर्वसम्प्राप्तिः तस्मै श्रीगुरवे नमः। चैतन्यं शाश्वतं शान्तं व्योमातीतं निरञ्जनं नादबिन्दुकलातीतं तस्मै श्रीगुरुवे नमः। स्थावरं जङ्गमं चैव तथा चैव चराचरं व्याप्तं येन जगत्सर्वं तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाताय तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त सर्वकर्मविदाहिने स्वात्मज्ञानप्रभावेण तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वं ज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथ श्रीजगन्नाथो मद्गुरु श्रीजगद्गुरु ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोः मूर्तिः पूजामूलं गुरोः पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोः कृपा। गुरुरादि अनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। सप्तसागरपर्यन्त तीर्थस्नानादिकं फलं गुरुरङ्घ्रिपयोबिन्दु सहस्रांशेन दुर्लभम्। हरौ रुष्टे गुरुस्त्राता गुरौ रुष्टे न कश्चन तस्मात् सर्वप्रयत्नेन श्रीगुरुं शरणं व्रजे। गुरुरेव जगत्सर्वं ब्रह्म विष्णुः शिवात्मकं गुरोः परतरं नास्ति तस्मात् सम्पूजयेत् गुरुं। ज्ञानं विज्ञानसहितं लभ्यते गुरुभक्तितः गुरोः परतरं नास्ति ध्येयसौ गुरुमार्गिभिः। यस्मात् परतरं नास्ति नेति नेतीति वै श्रुतिः मनसा वचसा चैव नित्यमाराधयेत् गुरुं। गुरोः कृपाप्रसादेन ब्रह्म विष्णु सदाशिवः समर्थः प्रभवादौ च केवलं गुरुसेवया। देवकिन्नरगन्धर्वः पितरो यक्षचारणाः मुनयः अपि न जानन्ति गुरुशुश्रूषणे विधिं। महाहङ्कारगर्वेण तपोविद्याबलान्वितः संसारकुहरावर्ते घटयन्त्रे यथा घटा। न मुक्ता देवगन्धर्वः पितरो यक्षकिन्नराः ऋषयः सर्वसिद्धाश्च गुरुसेवा पराङ्मुखाः।
ध्यानं शृणु महादेवी सर्वानन्दप्रदायकं सर्वसौख्यकरं नित्यं भुक्तिमुक्तिविधायकम् श्रीमत्परब्रह्मगुरुं स्मरामि श्रीमत्परब्रह्मगुरुं वदामि श्रीमत्परब्रह्मगुरुं नमामि श्रीमत्परब्रह्मगुरुं भजामि ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधि साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि नित्यं शुद्धं निराभासं निराकारं निरञ्जनं नित्यबोधं चिदानन्दं गुरुं ब्रह्म नमाम्यहम् हृदम्बुजे कर्णिकमद्य संस्थे सिंहासने संस्थितदिव्यमूर्तिं ध्यायेत् गुरुं चन्द्रकलाप्रकाशं चित्पुस्तकाभीष्टवरं दधानम् श्वेताम्बरं श्वेतविलेपपुष्पं मुक्ताविभूषं मुदितं द्विनेत्रं वामाङ्कपीठस्थितदिव्यशक्तिं मन्दस्मितं सान्द्रकृपानिधानम् आनन्दमानन्दकरं प्रसन्नं ज्ञानस्वरूपं निजबोधयुक्तं योगीन्द्रमीड्यं भवरोगवैद्यं श्रीमद्गुरुं नित्यमहं नमामि यस्मिन् सृष्टिस्थितिध्वंस निग्रहानुग्रहात्मकं कृत्यं पञ्चविधं शाश्वत भासते तं नमाम्यहम् प्रातः शिरसि शुक्लाब्जे द्विनेत्रं द्विभुजं गुरुं वराभययुतं शान्तं स्मरेत् तं नामपूर्वकम् न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं शिवशासनतः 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 इदमेव शिवं त्विदमेव शिवं त्विदमेव शिवं त्विदमेव शिवं मम शासनतो मम शासनतो मम शासनतो मम शासनतः एवं विधं गुरुं ध्यात्वा ज्ञानमुत्पद्यते स्वयं तत्सद्गुरुप्रसादेन मुक्तोऽहमिति भावये गुरुदर्शितमार्गेण मनः शुद्धिं तु कारयेत् अनित्यं खण्डयेत् सर्वं यत्किञ्चिदात्मगोचरम् ज्ञेयं सर्वस्वरूपं च ज्ञानं च मन उच्यते ज्ञानं ज्ञेयसमं कुर्यात् नान्यः पन्था द्वितीयकः एवं श्रुत्वा महादेवी गुरुनिन्दां करोति यः स याति नरकं घोरं यावच्चन्द्रदिवाकरौ यावत्कल्पान्तको देह तावदेव गुरुं स्मरेत् गुरुलोपो न कर्तव्यः स्वच्छन्दो यदि वा भवेत् हुङ्कारेण न वक्तव्यं प्राज्ञैः शिष्यैः कथञ्चन गुरोरग्रे न वक्तव्यम् असत्यं च कदाचन गुरुं त्वं कृत्य हुं कृत्य गुरुं निर्जित्य वादतः अरण्ये निर्जले देशे स भवेत् ब्रह्म राक्षस
मुनिभिः पन्नगैर्वापि सुरैर्वा शापितो यदि कालमृत्युभयात् वापि गुरुरक्षति पार्वती। अशक्ता हि शुराद्याश्च अशक्ता मुनयः तथा गुरुशापेन ते शीघ्रं क्षयं यान्ति न संशयः। मन्त्रराजम् इदं देवी गुरु इति अक्षरद्वयं स्मृतिवेदार्थवाक्येन गुरुः साक्षात् परं पदम्। श्रुतिस्मृति अविज्ञाय केवलं गुरुसेवकाः ते वै सन्न्यासिनः प्रोक्ता इतरे वेशधारिणः। नित्यं ब्रह्म निराकारं निर्गुणं बोधयेत् परं सर्वं ब्रह्म निराभासं दीपो दीपान्तरं यथा। गुरुः कृपाप्रसादेन आत्मारामं निरीक्षयेत् अनेन गुरुमार्गेण स्वात्मज्ञानं प्रवर्तते। आब्रह्मस्तम्भपर्यन्तं परमात्मस्वरूपकं स्थावरं जङ्गमं चैव प्रणमामि जगत्मयम्। वन्देऽहं सच्चिदानन्दं भेदातीतं सदा गुरुं नित्यं पूर्णं निराकारं निर्गुणं स्वात्मसंस्थितं। परात् परतरं ध्येयं नित्यमानन्दकारकं हृदयाकाशमध्यस्थं शुद्धस्फटिकसन्निभम्। स्फटिकप्रतिमारूपं दृश्यते दर्पणे यथा तथात्मनि चिदाकारम् आनन्दं सोऽहमित्युत। अङ्गुष्ठमात्रपुरुषं ध्यायतः चिन्मयं हृदि तत्र स्फुरति भावो यः शृणु तं कथयाम्यहम्। अगोचरं तथा अगम्यं नामरूपविवर्जितं निःशब्दं तद्विजानीयात् स्वभावं ब्रह्म पार्वती। यथा गन्धः स्वभावेन कर्पूरकुसुमादिषु शीतोष्णादिस्वभावेन तथा ब्रह्म च शाश्वतम्। स्वयं तथा विदो भूत्वा स्थातव्यं यत्र कुत्रचित् कीटभ्रमरवत् तत्र ध्यानं भवति तादृशम्। गुरुध्यानं तथा कृत्वा स्वयं ब्रह्ममयो भवेत् पिण्डे पदे तथा रूपे मुक्तौ नात्र संशयः। श्रीपार्वती उवाच पिण्डं किं नु महादेव पदं किं समुदाहृतं रूपातीतं च रूपं किम् एतत् आख्याहि शङ्कर। श्रीमहादेव उवाच पिण्डं कुण्डलिनी शक्तिः पदं हंसमुदाहृतं रूपं बिन्दु इति ज्ञेयं रूपातीतं निरञ्जनम्। पिण्डे मुक्तः पदे मुक्तः रूपे मुक्तः वरानने रूपातीते तु ये मुक्तः ते मुक्तः नात्र संशयः। स्वयं सर्वमयो भूत्वा परं तत्त्वं विलोकयेत् परात् परतरं नान्यत् सर्वमेतत् निरालयम्। तस्यावलोकनं प्राप्य सर्वसङ्गविवर्जितः एकाकी निःस्पृहः शान्तः
तिष्ठासे तत्प्रसादतः। लब्धं वाथ न लब्धं वा स्वल्पं वा बहुलं तथा निष्कामेनैव भोक्तव्यं सदा सन्तुष्टचेतसा। सर्वज्ञपदमित्याहुः देहि सर्वमयो बुधः सदानन्द सदा शान्तो रमते यत्र कुत्रचित्। यत्रैव तिष्ठते सोऽपि स देशः पुण्यभाजनं मुक्तस्य लक्षणं देवी तवाग्रे कथितं मया। उपदेश तथा देवी गुरुमार्गेण मुक्तिदः गुरुभक्तिः तथा ध्यानं सकलं तव कीर्तितम्। अनेन यद्भवेत् कार्यं तद्वदामि महामते लोकोपकारकं देवी लौकिकं तु न भावयेत्। लौकिकात् कर्मणो यान्ति ज्ञानहीना भवार्णवं ज्ञानी तु भावयेत् सर्वं कर्म निष्कर्म यत्कृतम्। इदं तु भक्तिभावेन पठते शृणुते यदि लिखित्वा तत्प्रदातव्यं तत्सर्वं सफलं भवेत्। गुरुगीतात्मकं देवी शुद्धतत्त्वं मयोदितं भवव्याधिविनाशार्थं स्वयम् एव जपेत् सदा। गुरुगीताक्षरेकं तु मन्त्रराजम् इमं जपेत् अन्ये च विविधा मन्त्राः कलानार्हन्ति षोडशीम्। अनन्तफलम् आप्नोति गुरुगीताजपेन तु सर्वपापप्रशमनं सर्वदारिद्र्यनाशनम्। कालमृत्युभयहरं सर्वसङ्कटनाशनं यक्षराक्षसभूतानां चोरव्याघ्रभयापहम्। महाव्याधिहरं सर्वं विभूतिसिद्धिदं भवेत् अथवा मोहनं वश्यं स्वयं एव जपेत् सदा। वस्त्रासने च दारिद्र्यं पाषाणे रोगसम्भवः मेदिन्यं दुःखमाप्नोति काष्ठे भवति निष्फलम्। कृष्णाजिने ज्ञानसिद्धिः मोक्षश्रीः व्याघ्रचर्मणि कुशासने ज्ञानसिद्धिः सर्वसिद्धिस्तु कम्बले। कुशैर्वा दुर्वया देवी आसने शुभ्रकम्बले उपविश्य ततो देवी जपेतेकाग्रमानसः। ध्येयं शुक्लं च शान्त्यर्थं वश्ये रक्तासनं प्रिये अभिचारे कृष्णवर्णं पीतवर्णं धनागमे। उत्तरे शान्तिकाम् अस्तु वश्ये पूर्वमुखो जपेत् दक्षिणे मारणं प्रोक्तं पश्चिमे च धनागम। मोहनं सर्वभूतानां बन्धमोक्षकरं भवेत् देवराजप्रियकरं सर्वलोकवशं भवेत्। सर्वेषां स्तम्भनकरं गुणानां च विवर्धनं दुष्कर्मनाशनं चैव सुकर्मसिद्धिदं भवेत्। असिद्धं साधयेत् कार्यं नवग्रहभयापहं दुःस्वप्ननाशनं चैव सुस्वप्नफलदायकम्। सर्वशान्तिकरं नित्यं
तथा वन्ध्यासु पुत्रदम् अवैधव्यकरं स्त्रीणां सौभाग्यदायकं सदा आयुरारोग्यमैश्वर्य पुत्रपौत्रप्रवर्धनम् अकामतः स्त्रीविधवा झपान्मोक्षमवाप्नुयात् अवैधव्यं सकामातु लभते चान्यजन्मनि सर्वदुःखभयं विघ्नं नाशयेत् शापहारकम् सर्वबाधाप्रशमनं धर्मार्थकाममोक्षदम् यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् कामितस्य कामधेनुः कल्पनाकल्पपादपः चिन्तामणिश्चिन्तितस्य सर्वमङ्गलकारकम् मोक्षहेतु जपेत् नित्यं मोक्षश्रियमवाप्नुयात् भोगकामो जपेद्यो वै तस्य कामफलप्रदम् जपेक्षाक्तश्च सौरश्च गणपत्यश्च वैष्णवः शैवश्च सिद्धिदं देवी सत्यं सत्यं न संशयः अथ काम्य जपे स्थानं कथयामि वरानने सागरे वा सरितातीरे अथवा हरिहरालये शक्तिदेवालये गोष्ठे सर्वदेवालये शुभे वटे च धात्रिमूले वा मठे वृन्दावने तथा पवित्रे निर्मले स्थाने नित्यानुष्ठानतोऽपि वा निर्वेदनेन मौनेन जपमेतं समाचरेत् श्मशाने भयभूमौ तु वटमूलान्तिके तथा सिद्ध्यन्ति धौतरे मूले च्युतवृक्षस्य सन्निधौ गुरुपुत्रो वरं मूर्खस्तस्य सिद्ध्यन्ति नान्यथा शुभकर्माणि सर्वाणि दीक्षाव्रततपांसि च संसारमलनाशार्थं भवपाशनिवृत्तये गुरुगीताम्भसि स्नानं तत्त्वज्ञः कुरुते सदा स एव च गुरुः साक्षात् सदा सद्ब्रह्मवित्तमः तस्य स्थानानि सर्वाणि पवित्राणि न संशयः सर्वशुद्धः पवित्रौसौ स्वभावात् यत्र तिष्ठति तत्र देवगणाः सर्वे क्षेत्रे पीठे वसन्ति आसनस्थः शयनो वा गच्छन् तिष्ठन् वदन्नपि अश्वारूढः गजारूढः सुप्त्वा जाग्रतोऽपि वा शुचिष्मांश्च सदा ज्ञानी गुरुगीताजपेन तु तस्य दर्शनमात्रेण पुनर्जन्म न विद्यते समुद्रे च यथा तोयं क्षीरे क्षीरं घृते घृतं भिन्ने कुम्भे यथाकाश तथात्मा परमात्मनि तथैव ज्ञानी जीवात्मा परमात्मनि लीयते ऐक्येन रमते ज्ञानी यत्र तत्र दिवानिशम् एवं विधो महामुक्तः सर्वदा वर्तते बुधः तस्य सर्वप्रयत्नेन भावभक्तिं करोति यः सर्वसन्देहरहितो मुक्तो भवति पार्वती भुक्तिमुक्तिद्वयं तस्य
जिह्वाग्रे च सरस्वती। अनेन प्राणिनः सर्वे गुरुगीताजपेन तु सर्वसिद्धिं प्राप्नुवन्ति भुक्तिं मुक्ति न संशयः। सत्यं सत्यं पुनः सत्यं धर्म्यं सांख्यं मयोदितं गुरुगीता समं नास्ति सत्यं सत्यं वरानने। एको देव एक धर्म एक निष्ठा परन्तपः गुरोः परतरं नान्यत् नास्ति तत्त्वं गुरोः परम्। माता धन्या पिता धन्यो धन्यो वंशः कुलं तथा धन्या च वसुधा देवी गुरुभक्तिः सुदुर्लभा। शरीरमिन्द्रियं प्राणाश्चार्थः स्वजनबान्धवाः माता पिता कुलं देवी गुरुरेव न संशयः। आकल्पजन्मना कोट्या जपव्रतः तपः क्रिया तत्सर्वं सफलं देवी गुरुसन्तोषमात्रतः। विद्या तपोबलनैव मन्दभाग्याश्च ये नरः गुरुसेवां न कुर्वन्ति सत्यं सत्यं वरानने। ब्रह्म विष्णु महेशाश्च देवर्षि पितृकिन्नराः सिद्धचारणयक्षाश्च अन्यःपि मुनयः जनाः। गुरुभावः परं तीर्थम् अन्यतीर्थं निरर्थकम् सर्वतीर्थाश्रयं देवी पादाम्गुष्ठं च वर्तते। जपेञ्जयमाप्नोति चानन्तफलम् आप्नुयात् हीनकर्म त्यजन् सर्वं स्थानानि चाधमानि च। जपं हीनासनं कुर्वन् हीनकर्म फलप्रदम् गुरुगीतां प्रयाणे वा सङ्ग्रामे रिपुसङ्कटे। जपन् जयमवाप्नोति मरहणे मुक्तिदायकं सर्वकर्म च सर्वत्र गुरुपुत्रस्य सिद्ध्यति। इदं रहस्यं नो वाच्यं तवाग्रे कथितं मया सुगोप्यं च प्रयत्नेन मम त्वं च प्रियात्विति। स्वामी मुख्य गणेशादि विष्णु आदीनां च पार्वती मनसापि न वक्तव्यं सत्यं सत्यं वदाम्यहम्। अतीव पक्वचित्ताय श्रद्धा भक्तियुताय च प्रवक्तव्यम् इदं देवी ममात्मासि सदा प्रिये। अभक्ते वञ्चके धूर्ते पाखण्डे नास्तिके नरे मनसापि न वक्तव्या गुरुगीता कदाचन। संसारसागरसमुद्धरणेकमन्त्रं ब्रह्मादिदेवमुनिपूजितसिद्धमन्त्रं दारिद्र्यदुःखभयरोगविनाशमन्त्रं वन्दे महाभयहरं गुरुराजमन्त्रम्। इति श्रीस्कन्दपुराणे उत्तरखण्डे ईश्वरपार्वतीसंवादे गुरुगीता समाप्ता। श्रीगुरुदेवचरणार्पणमस्तु। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य
पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। सद्गुरुनाथ महाराज की